मन्यपभुतो तजिषभे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः जातयिषः शिवतमा शिवम् बभूवते धनुः शिवाजरव्या जातपदयानो रुद्रमृडया नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमः सोमाय च रुद्राय च नमः साम्राय चारुणाय च नमः शङ्काय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हरीयरे च नमो